ॐ श्रीगणेशाय नमः। अथ श्री पञ्चमुखी हनुमत् कवचम् विनियोगः। ॐ अस्य श्री पञ्चमुखी हनुमत् स्तोत्रस्य श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्रीरामचन्द्रो देवता, सीता इति बीजं, हनुमान् इति शक्तिः। हनुमत्प्रीत्यर्थे जपे पाठे विनियोगः। पुनर्हनुमान् इति बीजम्, ॐ वायुपुत्राय इति शक्तिः, अञ्जनासुतायेति कीलकम्। श्रीरामचन्द्रवरप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अञ्जनासुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ सीताशोकनिवारणाय करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वखट्। ॐ अग्निगर्भाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वषट्। ॐ पञ्चमुखी हनुमते अस्त्राय फट्। ॐ पञ्चमुखी हनुमते स्वाहा इति दिग्बन्धः। ध्यानं। वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिं हलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहम्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदाहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मण महाकपि सैन्यप्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 ढं। कूर्ममूर्तये पञ्चमुखी हनुमते परयन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं यं चं छं जं झं यं टं ठं डं ढं अणं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं क्षं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्ष गृहपरयन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वमर्त्यवशङ्करं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदाम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं श्रीहनुमद्देवार्पणमस्तु। वन्दे वानरनारसिंहखगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदाहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय। सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मण महाकपि सैन्यप्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते पर्यन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं यं चं छं जं झं यं टं ठं डं ढं अणं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं क्षं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस साकिनी डाकिनी अन्तरिक्ष गृहपरयन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वमर्त्यवशङ्करं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदाम्। अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं। नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं। दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीहनुमद्देवार्पणमस्तु। वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा। हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदाहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मण महाकपि सैन्यप्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते पर्यन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं यं चं छं जं झं यं टं ठं डं ढं अणं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं क्षं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्ष गृहपरयन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वमर्त्यवशङ्करं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदाम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं श्रीहनुमद्देवार्पणमस्तु। वन्दे वानरनारसिंहखगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदाहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मण महाकपि सैन्यप्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते परयन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं यं चं छं जं झं यं टं ठं डं ढं अणं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं क्षं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्ष गृहपरयन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वमर्त्यवशङ्करं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं श्रीहनुमद्देवार्पणमस्तु। वन्दे वानरनारसिंहखगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदाहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय। सूर्यबिम्बफल सेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मण महाकपि सैन्यप्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते परयन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं यं चं छं जं झं यं टं ठं डं ढं अणं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं क्षं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्ष गृहपरयन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वमर्त्यवशङ्करं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं। सर्वैश्वर्यप्रदायकं। दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीहनुमद्देवार्पणमस्तु। वन्दे वानरनारसिंहखगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा। हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदाहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफल सेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मण महाकपि सैन्यप्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते पर्यन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं यं चं छं जं झं यं टं ठं डं ढं अणं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं क्षं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय। महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्ष गृहपरयन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वमर्त्यवशङ्करं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं श्रीहनुमद्देवार्पणमस्तु। वन्दे वानरनारसिंहखगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदाहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मण महाकपि सैन्यप्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते पर्यन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं यं चं छं जं झं यं टं ठं डं ढं अणं। तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं क्षं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्ष गृहपरयन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वमर्त्यवशङ्करं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदाम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं श्रीहनुमद्देवार्पणमस्तु। वन्दे वानरनारसिंहखगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदाहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मण। महाकपि सैन्यप्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते पर्यन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं यं चं छं जं झं यं टं ठं डं ढं अणं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं क्षं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस साकिनी डाकिनी अन्तरिक्ष गृहपरयन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वमर्त्यवशङ्करं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदाम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनं। एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्री हनुमद्देवार्पणमस्तु।